स्वस्तिरव्ययः स्वस्ति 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 दक्षिणः आरोग्यकुण्डली चक्री विघ्नभूषितशासनः शब्दाधिका शब्दसमासिरः सर्वनेत्रः अपूर्वराकेशलौदक्षो दक्षिणाक्षमिणापरः विद्युत्तमो वेदमया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनापर्यवस्थितः अनन्तरूपोऽनन्तस्तीजितमन्योपयापः चतुरस्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिभूतो लक्ष्मी सुवीरो रुचिरागरः जनो जनधर्मादि भीमोऽपि पराक्रमः आधारविलयो दाता भक्तः प्रजागरः श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वनमाली गदीशार्गी शंकी चक्री च नन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वनमाली गदीशार्गी शंकी चक्री च नन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ओम नमः इति कीर्तनीयस्य केशवस्य महात्मनः नानां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यैदं श्रीयास्य यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमोऽपि यजमानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदर समृद्धः शूद्रस्मवाप्नुयात् धर्मादि चाप्नुयात् धर्मम् अर्थादि चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजां भक्तिमान् यः सतोताय शुचिसद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो दुतिमान् बलरूपगुणान्वितः वेदार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येदापन्न आपदः दुर्गाणि नितरत्यासु पुरुषः पुरुषोत्तमं सुवर्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणं सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं सवमधीयाना श्रद्धा भक्तिसमन्वितः युजेतात्मा सुखशान्ति श्रुतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे नक्षत्रं मधुसोमोदले वासुदेवस्य वीरेण सस्रासुरगन्धर्वं शैलक्षौरराक्षसं जगत्पते वर्ततेजं कृष्णस्य चराचरं इन्द्रियाणि मनोबुद्धिः सर्वं तेजोबलं निधिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पितः आचारप्रभवो धर्मो धर्मस्य प्रभुरक्षकः ऋषयपितरो देवा महाभूतादिराघवः जङ्गमाजङ्गमं चेदं जगन्नारायणो भवं योगो ज्ञान